घोनीघर्घरनिस्वनाञ्चितमुखां कौटिल्यचिन्तां पराम् उग्रां कालिमकालमेघपटलच्छन्नोरुतेजस्विनीं क्रूरां दीर्घविनीलरोमपटलामश्रूयतामीश्वरीं ध्यायेत् क्रोडमुखीं त्रिलोकजननीमुग्रासिदण्डान्विताः घोनीघर्घरनिस्वनाञ्चितमुखां कौटिल्यचिन्तां पराम् उग्रां कालिमकालमेघपटलच्छन्नोरुतेजस्विनीं क्रूरां दीर्घविनीलरोमपटलामश्रूयतामीश्वरीं ध्यायेत् क्रोडमुखीं त्रिलोकजननीमुग्रासिदण्डान्विताः घोनीघर्घरनिस्वनाञ्चितमुखां कौटिल्यचिन्तां पराम् उग्रां कालिमकालमेघपटलच्छन्नोरुतेजस्विनीं क्रूरां दीर्घविनीलरोमपटलामश्रूयतामीश्वरीं ध्यायेत् क्रोडमुखीं त्रिलोकजननीमुग्रासिदण्डान्विताः घोनीघर्घरनिस्वनाञ्चितमुखां कौटिल्यचिन्तां पराम् उग्रां कालिमकालमेघपटलच्छन्नोरुतेजस्विनीं क्रूरां दीर्घविनीलरोमपटलामश्रूयतामीश्वरीं ध्यायेत् क्रोडमुखीं त्रिलोकजननीमुग्रासिदण्डान्विताः घोनीघर्घरनिस्वनाञ्चितमुखां कौटिल्यचिन्तां पराम् उग्रां कालिमकालमेघपटलच्छन्नोरुतेजस्विनीं क्रूरां दीर्घविनीलरोमपटलामश्रूयतामीश्वरीं ध्यायेत् क्रोडमुखीं त्रिलोकजननीमुग्रासिदण्डान्विताः घोनीघर्घरनिस्वनाञ्चितमुखां कौटिल्यचिन्तां पराम् उग्रां कालिमकालमेघपटलच्छन्नोरुतेजस्विनीं क्रूरां दीर्घविनीलरोमपटलामश्रूयतामीश्वरीं ध्यायेत् क्रोडमुखीं त्रिलोकजननीमुग्रासिदण्डान्विताः घोनीघर्घरनिस्वनाञ्चितमुखां कौटिल्यचिन्तां पराम् उग्रां कालिमकालमेघपटलच्छन्नोरुतेजस्विनीं क्रूरां दीर्घविनीलरोमपटलामश्रूयतामीश्वरीं ध्यायेत् क्रोडमुखीं त्रिलोकजननीमुग्रासिदण्डान्विताः घोनीघर्घरनिस्वनाञ्चितमुखां कौटिल्यचिन्तां पराम् उग्रां कालिमकालमेघपटलच्छन्नोरुतेजस्विनीं क्रूरां दीर्घविनीलरोमपटलामश्रूयतामीश्वरीं ध्यायेत् क्रोडमुखीं त्रिलोकजननीमुग्रासिदण्डान्विताः घोनीघर्घरनिस्वनाञ्चितमुखां कौटिल्यचिन्तां पराम् उग्रां कालिमकालमेघपटलच्छन्नोरुतेजस्विनीं क्रूरां दीर्घविनीलरोमपटलामश्रूयतामीश्वरीं ध्यायेत् क्रोडमुखीं त्रिलोकजननीमुग्रासिदण्डान्विताः
घोनीघर्घरनिस्वनाञ्चितमुखां कौटिल्यचिन्तां पराम् उग्रां कालिमकालमेघपटलच्छन्नोरुतेजस्विनीं क्रूरां दीर्घविनीलरोमपटलामश्रूयतामीश्वरीं ध्यायेत् क्रोडमुखीं त्रिलोकजननीमुग्रासिदण्डान्विता घोनीघर्घरनिस्वनाञ्चितमुखां कौटिल्यचिन्तां पराम् उग्रां कालिमकालमेघपटलच्छन्नोरुतेजस्विनीं क्रूरां दीर्घविनीलरोमपटलामश्रूयतामीश्वरीं ध्यायेत् क्रोडमुखीं त्रिलोकजननीमुग्रासिदण्डान्विता